तुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्योर्मोक्षियमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्मि वन्दनात् मृत्युर्मोक्ष्यमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं
पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्युर्मुक्ष्ये मामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मृत्युर्मोक्ष्यमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मृत्युर्मुक्ष्ये मामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मृत्युर्मोक्ष्ये मामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मृत्युर्मुक्ष्ये मामृतात् त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मृत्युर्मोक्ष्ये मामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनात् मृत्युर्मुक्ष्ये मामृतात्